जाताय वै नमो नमः भवे भवेनाति भवे भवसमान् भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमो श्रेष्ठाय नमो नमो कालाय नमो कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः भूतमनन्मनाय नमः अघोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः नमस्ते अस्मद्रूपेभ्यः ईशान सर्वविद्यानामीश्वर सर्वभूतानां ब्रह्माधिपते ब्रह्मणोऽधिपते ब्रह्मा ओमे अस्तु सदा शिवो शुद्धोदकेन स्नापयामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं पूर्वार्कमे वन्दना मृत्योर्वक्ष्यमृतात् तस्मना परिकल्पयामि विद्यापनं वन्दारयामि अलङ्करणा पक्ष्वान् ओम वनस्पतिरसोपेतो गन्धाढ्योत्तमः अग्रे सर्वदेवानां लोकोऽयं प्रयुज्यतां दिव्यारूपमाज्ञापयामि सप्रकाशमहादेव सर्वान्तस्थिरापः सदाभ्यन्तरं ज्योतिर्दीपोऽयं प्रयुज्यतां हिरण्यपात्रं मदो अपूर्णं ददाति मदव्योसानीति एकदा ब्रह्मणो परति